शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। नमो पात्रनमस्ताद्विलक्षयद्वारा श्रीपरमेश्वरप्रीत्यर्थम् तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदे लक्ष्मीपदे देन्द्रियं स्मरामि। शुभे दिने शोभने मुहूर्ते अद्य ब्रह्मणः द्वितीयपदार्थे श्वेतपदार्थकृते वैवस्वतमन्वन्तरेष्टाभिहं सृजने कलियुगे प्रथमे पादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणे पार्श्वे रकाब्दे अस्मिन् वर्तमाने व्यावहारिके प्रथमपादे षष्टिसंवत्सराणां मध्ये क्रोधिनाम संवत्सरे उत्तरायणे ग्रीष्मऋतुमिथुनमासे शुक्लपक्षे नवम्या सुखलितो वासरः स्थिरवासरयुक्तायां हस्तनक्षत्रयुक्तायां शुभनक्षत्रशुभयोः विशेषेण विशिष्टायां स्यां वर्तमानायां शुभादिनो सर्वेषां भारतीयानां सर्वेषां भक्तमहाजनानाम् आर्द्रानक्षत्रे मिथुनरादौ जातानां ह्रीं जगदात्मानं सरस्वतीन्द्राणाम् अनुराधानक्षत्रे वृश्चिकरादौ जास्य श्री नरेन्द्र दामोदर दास मोडी नामधेयस्य एतेषां यजमानानां सर्वेषां क्षेम अभिवृद्ध्यर्थं कृतकरिष्यमाण अष्टादशदिनसाध्यप्रयुक्त अद्य नवमदिनं प्रयुक्तपूजा जपहोमकर्म करिष्यामः। त्वं ब्रह्मज्ञानं ब्रह्मवरष्टादिशीमदस्सुरशोभेन आवः स्तौध्यामस्य विष्णुभजस्य योनिमरदस्य विमः देवावत्यविदात्मना तच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः प्रोज्याग्रेयाक्षसाङ्गोलान् सिद्धिकर्मविदादिनः वामङ्गयामि कुम्भे सन्धासल्यं करकर्मणि पृथ्वराजसमद्भूता साधायः पल्लवद्भयः विश्वान् कुम्भे सर्वयामि सर्वधर्मावनत्तये नारिकेलसमद्भूतत्रणे ग्रहसंविदा शिखयादिनिहं सर्वं भावं वेदान्नमेव च तहिरत्राणिराजनेर्वादितविदाभगः भागञ्चित्रमीः वाहे इमं मे वरुणश्रुधिहवमध्यानमृगया वामनस्य राजिहे तत्त्वायाभिब्रह्मणा वन्दमानं प्रदासास्ते यजमानो हविर्भिः अहेरमानो वर्णेह भोग्दुर्शकं समाहनाशि प्रमोषीः वरस्वरं येषु कुम्भेन निगलदीप्ताधिपतिं श्रीवरुणं ध्यायामि वरुणमावाहयामि वरुणीडमादनं वरुणाय नमः दशवादने स्वच्छितं सहस्रदीर्घः वरुणः सहस्राक्षसहस्रारे सभानिं विश्वतो वृत्वा अत्यधिकदत्तसाङ्गुलाभिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्राभिरन्मणीं लक्ष्मीं जातवेदो नमावः अस्मिन्मण्डले लक्ष्मीनारायणं ध्यायामि आवाहयामि कृष्णाय गोविन्दाय गोपीधनवल्लभाय वराय परमपुरुषाय परमात्मने परमेन्द्रवरुधाय सहस्रायं गणनं गणमत्योर्मोदय मोदय भगवते महासुरशनाय धीरे भालापरीराय सर्वैश्वराय महद्ब्रह्मणे परञ्ज्योतिषे स्वाहा ह्रीं ह्रीं क्लीं सहस्रारभं स्वाहा तत्कुम्भे सुदर्शनमहाविष्णुं ध्यायामि आवाहयामि अस्मिन्मण्डले आर्द्रानक्षत्रदेवतां रुद्रं ध्यायामि आवाहयामि अनुराधानक्षत्रदेवतां मित्रं ध्यायामि आवाहयामि यामाग्ने भागिरकं धर्ममता भागं दिगेरदले भागमग्नेदं गर्वामग्ने भागिनं गुरु मण्डले भाग्यप्रदेवतां महालक्ष्मीं ध्यायामि आवाहयामि परिवारभ्यो देवताभ्यो नमः समर्पयामि वादयोः वाद्यं समर्पयामि अर्घ्यं समर्पयामि आधमनीयं समर्पयामि भूर्भुवस्सुवां समर्पयामि नानान्तरमाचमनीयं समर्पयामि वस्त्रोत्तरीभ्यो विविधाभरणार्थं पुष्पाणि समर्पयामि दिव्यगन्धान् धारयामि उपरिहरिद्रा कुङ्कुमं समर्पयामि अक्षतां समर्पयामि पुष्पमालां समर्पयामि पुष्पै पूजयामि नमः प्रदेशदे नमः स्वरूपिणे
ॐ पतये नमः ॐ नगरवाहनाय नमः ॐ दीर्घराजाय नमः ॐ जनाधिपतये नमः ॐ वरुणाय नमः ॐ अच्युताय नमः ॐ अनन्ताय नमः ॐ गोविन्दाय नमः ॐ केशवाय नमः ॐ नारायणाय नमः ॐ माधवाय नमः ॐ गोविन्दाय नमः ॐ विष्णवे नमः ॐ मधुसूदनाय नमः ॐ त्रिविक्रमाय नमः ॐ वामनाय नमः ॐ श्रीधराय नमः ॐ ऋषिकेशाय नमः ॐ पद्मनाभाय नमः ॐ दामोदराय नमः सुदाय नमः विष्णवे नमः भद्रदेवताय रुद्राय नमः भद्रदेवताय मित्राय नमः पुण्यदेवताभ्यो नमः समर्पयामि। ॐ श्री गुरुभ्यो नमः विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ श्री दयानन्देश्वराय नमः। पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वाम् अनुसन्दधामि भगवद्गीते भवद्वेषिणीम्। ॐ श्री परमात्मने नमः। अथ नवमोऽध्यायः। श्री भगवानुवाच इदं तु ते गुह्यतमम् प्रवक्ष्याम्यनसूयवे ज्ञानविज्ञानसहितं यज्ञात्वा मोक्ष्यसे शुभात्। ॐ ह्रीं ह्रीं क्लीं सरस्वतीं फट् स्वाहा। राजविद्या राजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुमव्ययम्। ॐ ह्रीं ह्रीं क्लीं सरस्वतीं फट् स्वाहा। अश्रद्धधानाः पुरुषाः धर्मस्यास्य परन्तप अप्राप्य मां निवर्तन्ते मृत्युसंसारवर्त्मनि। ॐ श्रीं ह्रीं क्लीं सरस्वतीं फट् स्वाहा। मया ततमिदं सर्वं जगदव्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहं तेष्वस्थितः। ॐ श्रीं ह्रीं क्लीं सरस्वतीं फट् स्वाहा। न च मत्स्थानि भूतानि पश्य मे योगमैश्वरम् भूतभृन्न च भूतस्थः ममात्मा भूतभावनः। ॐ श्रीं ह्रीं क्लीं सरस्वतीं फट् स्वाहा। यथाकाशस्थितो नित्यं वायुः सर्वत्र गोमहान् तथा सर्वाणि भूतानि मस्तानीत्युपधारय। ॐ श्रीं ह्रीं क्लीं सरस्वतीं फट् स्वाहा। सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकां कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम्। ॐ श्रीं ह्रीं क्लीं सरस्वतीं फट् स्वाहा। प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्रामम् इमं कृत्स्नम् अवशं प्रकृतेर्वशात्। ॐ श्रीं ह्रीं क्लीं सरस्वतीं फट् स्वाहा। यजमां तानि कर्माणि निबध्नन्ति धनञ्जय उदासीनवदासीनम् असक्तं तेषु कर्मसु। ॐ श्रीं ह्रीं क्लीं सरस्वतीं फट् स्वाहा। मयाध्यक्षेण प्रकृतिः सूयते सचराचरम् हेतुनानेन कौन्तेय जगद्विपरिवर्तते। ॐ श्रीं ह्रीं क्लीं सरस्वतीं फट् स्वाहा। अवजानन्ति मां मूढाः मानुषीं तनुमाश्रितं
हरं भावमजानन्तः मम भूतमहेश्वरम् ॐ श्रीं ह्रीं क्लीं सरस्वरहं भट् स्वाहा मोगाशमोघकर्मणः मोगयज्ञानविचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिताः ॐ श्रीं ह्रीं क्लीं सरस्वरहं भट् स्वाहा महात्मानस्तु मां पार्थ दैवीं प्रकृतिम् आश्रिताः भजन्त्यनन्यमनसः ज्ञात्वा भूतादिमव्ययम् ॐ श्रीं ह्रीं क्लीं सरस्वरहं भट् स्वाहा सततं कीर्तयन्तो मां यतन्तस्तदृढव्रताः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते ॐ श्रीं ह्रीं क्लीं सरस्वरहं भट् स्वाहा ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम् ॐ श्रीं ह्रीं क्लीं सरस्वरहं भट् स्वाहा अहं क्रतुरहं यज्ञः स्वधाहमहं औषधम् मन्त्रोऽहम् अहमेवाज्यम् अहम् अग्निरहं हुतम् ॐ श्रीं ह्रीं क्लीं सरस्वरहं भट् स्वाहा पितामहस्य जगतः माता धाता पितामहः वेद्यं पवित्रमोङ्कारः ऋक्सामयजुरेव च ॐ श्रीं ह्रीं क्लीं सरस्वरहं भट् स्वाहा गतिर्भर्ता प्रभुः साक्षी निवासः शरणं सुहृत् प्रभवः प्रलयस्थानं निदानं बीजमव्ययम् ॐ श्रीं ह्रीं क्लीं सरस्वरहं भट् स्वाहा तपाम्यहम् अहं वर्षं निगृह्णात्युत्सृजामि च अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन ॐ श्रीं ह्रीं क्लीं सरस्वरहं भट् स्वाहा त्रैविद्या मां सोमपाः पूतपापाः यज्ञे दृष्ट्वा स्वर्गतिं प्रार्थयन्ते हे पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् ॐ श्रीं ह्रीं क्लीं सरस्वरहं भट् स्वाहा ते तं भुक्त्वा स्वर्गलोकं विशालम् क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयी धर्ममनुप्रपन्नाः गतागतं कामकामा लभन्ते ॐ श्रीं ह्रीं क्लीं सरस्वरहं भट् स्वाहा अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्यभियुक्तानां योगक्षेमं वहाम्यहम् ॐ श्रीं ह्रीं क्लीं सरस्वरहं भट् स्वाहा येऽप्यन्यदेवता भक्ताः यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय यजन्त्यविधिपूर्वकम् ॐ श्रीं ह्रीं क्लीं सरस्वरहं भट् स्वाहा अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्त्वेनाश्चवन्ति ते ॐ श्रीं ह्रीं क्लीं सहस्ररहं भट् स्वाहा यान्ति देवव्रता देवान् पितॄन् यान्ति पितृव्रताः भूतानि यान्ति भूतेभ्यः यान्ति मध्याजिनोऽपि माम् ॐ श्रीं ह्रीं क्लीं सहस्ररहं भट् स्वाहा पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्युपहृतम् अश्नामि प्रयतात्मनः ॐ श्रीं ह्रीं क्लीं सहस्ररहं भट् स्वाहा यत्करोषि यदश्नासि यज्जुहोषि ददासि यत्
यत्तत् पश्यति कौन्तेय तत्कुरुष्व मदर्पणम् ॐ श्रीं ह्रीं क्लीं सहस्रारहं फट् स्वाहा शुभाशुभफलैरेवं मोक्ष्यसे कर्मबन्धनैः संन्यासयोगयुक्तात्मा विमुक्तो माम् उपैष्यसि ॐ श्रीं ह्रीं क्लीं सहस्रारहं फट् स्वाहा समोऽहं सर्वभूतेषु न मे द्वेष्योऽस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयि ते तेषु चाप्यहम् ॐ श्रीं ह्रीं क्लीं सहस्रारहं फट् स्वाहा अपि चेत् सुदुराचारः भजते मामनन्यभाग् साधुरेव समन्तव्यः सम्यग् व्यवसितो हि सः ॐ श्रीं ह्रीं क्लीं सहस्रारहं फट् स्वाहा क्षिप्रं भवति धर्मात्मा स्वस्थान्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्तः प्रणश्यति ॐ श्रीं ह्रीं क्लीं सहस्रारहं फट् स्वाहा मां हि पार्थव्यपाश्रित्य येऽपि स्युः पापयोनयः स्त्रियो वैश्यास्तथा शूद्राः तेऽपि यान्ति परां गतिम् ॐ श्रीं ह्रीं क्लीं सहस्रारहं फट् स्वाहा किं पुनर्ब्रह्मणः पुण्याः भक्तारादर्शयस्तथा अनित्यम् असुखं लोकम् इमं प्राप्य भजस्व माम् ॐ श्रीं ह्रीं क्लीं सहस्रारहं फट् स्वाहा मन्मना भव मद्भक्तः मद्याजी मां नमस्कुरु मामे वैष्यसि युक्त्येवम् आत्मानं मत्परायणः ॐ श्रीं ह्रीं क्लीं सहस्रारहं फट् स्वाहा ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे राजविद्या राजगुह्ययोगो नाम नवमोऽध्यायः।